तेषु विघ्नसुरा तेने ब्रह्महृदाया आदिकवये मुह्यन्तीं सूरयः तेजो वारिमदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तु गोहकं सत्यं परं धीमहि धर्मप्रोज्झितकैतवोत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तुशिवदं तापत्रयोन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते कृतिभिः विपूर्वित्तत्क्षणात् निगमकल्पतरोर्गलितं फलं शुकमकादमृतद्रवसंयुतं पिबतभागवतं रसमालयं मुहुरहो रसिकाः भुवि भावुकाः श्रीगुरुभ्यो नमः हरिः ॐ तृतीयाध्याये यस्याम्बशिशयानस्य योगनिद्रां वितन्वतः नाभिह्रदाम्बुजात् आसीत् ब्रह्मा विश्वसृदाम्पतिः यस्य अवयवसंस्थानैः कल्पितः लोकविस्तरः तद्वै भगवतो रूपं विशुद्धं सत्त्वमूर्जितम् इति एतत् सर्वम् उक्तं परन्तु अन्यैः किं व्याख्यायते अत्र विशुद्धं सत्त्वम् ऊर्जितं भगवतः रूपम् इति उक्तमस्ति परन्तु शुद्धसत्त्वात्मकं शरीरं भगवतः आसीत् इति अन्यैः लिखितमस्ति परन्तु भगवतः कदापि प्राकृतशरीरं न भवति अप्राकृतज्ञानानन्दमयशरीरमेव एवञ्च अत्र किमुक्तं भवति विशुद्धं सत्त्वम् ऊर्जितम् इति लिखितमस्ति परन्तु तस्य अर्थः किं विशुद्धं रूपम् अर्थात् दोषरहितम् अनन्तरं सत्त्वम् ऊर्जितम् ऊर्जितं भगवतः रूपं नाम ऊर्जितं नाम अत्यन्त उत्कृष्टं भगवतः रूपं सत्त्वम् इत्यस्य अर्थः कः सत् सत् इति वर्तते सत् त्वं सत् इत्यस्य अस्माकं वेदान्तशास्त्रे उत्तमम् इत्येव अर्थः वर्तते न पुनः सत्त्वं नाम प्रकृतिमध्ये यः सत्त्वगुणः वर्तते तादृशसत्त्वगुणविशिष्टं शरीरम् इति न अर्थः सत्त्वं सत् नाम अत्यन्त उत्तमं त्वा इति वर्तते त्वा इति प्रत्ययस्य स्वार्थे त्वप्रत्ययः इत्यपि वक्तुं शक्यते सत्त्वं नाम उत्तमम् इत्येव अर्थं वक्तुं शक्यते अथवा बलज्ञानैः बलज्ञानादिभिः यदि तद्रूपं विशिष्टं भवति तर्हि सत्त्वम् इति उच्यते शास्त्रेषु अतः सत्त्वं नाम बलज्ञानादिविशिष्टम् उत्तमं भगवतः उत्कृष्टं रूपम् इत्येव अर्थः इति मत्स्यपुराणे एतत् उक्तमस्ति अतः मत्स्यपुराणे एव एतद् उक्तमस्ति अतः सत्त्वं नाम प्रकृतिगतसत्त्वगुणविशिष्टं भगवतः रूपम् इति न अर्थः यतः कदापि भगवतः सत्त्वगुणरजोगुणतमोगुणानां स्पर्शः न भवति न खलु भगवतः प्राकृतो जातुदेहः जातु कदाचिदपि भगवतः प्राकृतदेहः न भवति एव इति उक्तम् अनन्तरं किमुच्यते पश्यन्त्यदो रूपमदप्रचक्षुतः सहस्रपादोरुभुजाननद्भुतं सहस्रमूर्धश्रवणाक्षिनासिकं सहस्रमौल्यं वरकुण्डलोल्लसते भगवतः ब्रह्माण्डव्यापि रूपं वर्तते तद्रूपं ब्रह्मणः उत्पत्तिस्थानं तद्रूपं तद्रूपस्य नामधेयं किं पद्मनाभरूपम् इति उच्यते
பத்மநாப ரூபம் சமக்ர பிரம்மாண்ட வியாபி பவதி. வியாபி தத்ரூபம், வியாபி இது கதம், வியாபி வியாபினி வியாபினி இது நபம்சகலிங்கே பவதி. அத சமக்ர பிரம்மாண்ட வியாபி தத்ரூபம் பகவதஹ பத்மநாப ரூபம். தஸ்மாத் பத்மநாப ரூபம் வர்த்ததே கில, தஸ்மாதேவ ஸ்வேதத்வீபஹ அனந்தாசனம் வைகுண்டஹ இதி லோகத்ரயம் உச்சதே. தத்ர பகவதஹ யானி ரூபாணி சந்தி, இதானிம் ஸ்வேதத்வீபஹ வர்த்ததே. ஸ்வேதத்வீபே பகவதஹ நாராயண ரூபம் வர்த்ததே. அனந்தரம் வாசுதேவ ரூபம் வர்த்ததே அனந்தாசனே. அனந்தரம் வைகுண்டே வைகுண்டநாமக ரூபம் வர்த்ததே. ஏவஞ்ச ஏதானி பகவதஹ ரூபாணி ஏவம் தசாவதாரேஷு யானி ரூபாணி அஸ்மாபிஹி கதிதானி சந்தி. மத்ஸ்யகூர்ம வராஹ நரசிம்ம வாமன ராம பரிசுராம பரிசுராம ராம கிருஷ்ண புத்த கல்கி இத்தியாதீனி யானி தசாவதார ரூபாணி சந்தி. அன்யான்யபி யானி ரூபாணி சந்தி, தானி சர்வாண்யபி ரூபாணி பத்மநாப ரூபாத் பஹிர் ஆகதானி. சர்வாண்யபி ரூபாணி பத்மநாப ரூபாதேவ ஆவிர்பவந்தி. அனந்தரம் புனஹ தத்ரைவ விலீயந்தே சர்வாண்யபி ரூபாணி தத்ரைவ புனஹ கச்சந்தி. அனந்தரம் தேவாஹ வர்த்தந்தே மானவாஹ வர்த்தந்தே ஏதே புனஹ பகவதஹ அம்சரூபாஹ இதி ந அர்த்தஹ. அம்சாம்ச ரூபா ரூபாஹ அபி ந பவந்தி தே. பகவதஹ அல்பாம்சேன அல்பாம்ச விசிஷ்டாஹ பவந்தி தாவதேவ புனஹ விசேஷாம்ச விசிஷ்டத்துவம் தத்ர நாஸ்தி இதி உச்சதே. ஏதன் நானாவதாராணாம் நிதானம் பீஜம் அவ்யம் யஸ்ய யஸ்ய அம்சாம்சேன ஸ்ருஜ்யந்தே தேவத்ரியங் நராதயஹ இதி ஸ்லோகஹ. அத்ர கிம் உச்சதே, யஸ்ய ஏதன் நானாவதாராணாம் நிதானம் நானாவதாராணாம் மத்ஸ்ய கூர்ம வராஹ நரசிம்ம இத்யாதி நானாவதாராணாம் நிதானம் பவதி. நிதானம் காரணம் பவதி, கிம் தத் காரணம், பத்மநாப ரூபமேவ ஏதத் காரணம் பவதி இதி அத்ர உச்சதே, அஸ்மாபிஹி உச்சதே. அனந்தரம் ஏவஞ்ச ஏதன்னார அனந்தரம் ஏத பீஜம் ஏதத் மத்ஸ்யாதி நானாவதாராணாம் பீஜம் வெஞ்சகம் நிதானம் காரணம் இதி அர்த்தம். அந்ததோ அத்ர சர்வாவதாராஹ நிதீயந்தே நிதானம் இதி உச்சந்தி இத்யஸ்ய அர்த்தக்கஹ பீஜம் இத்யஸ்ய காரணம் இதி அர்த்தம் உக்தம். நிதானம் இதி புனஹ வர்த்தந்தே. நிதானம் இத்யஸ்ய அர்த்தக்கஹ நிதீயந்தே அர்த்தாத் யானி ரூபாணி அஸ்மாபிஹி இதானிம் உக்தானி அந்ததஹ அத்ர சர்வாவதாராஹ நிதீயந்தே ஏகீக்ரியந்தே இதி நிதானம். அனந்தரம் அவ்யயம் இதி வர்த்ததே. நவ்யேதி அவ்யயம், ந வேதி நாஷ நாஷதாம் நகச்சதி இதி அவ்யயம் ரூபம் இதி உச்சதே. யஸ்ய பத்மநாபஸ்ய அம்சாம்சேன அர்த்தாத் அம்சாம்சேன இத்யஸ்ய அர்த்தகஹ பத்மநாபஸ்ய ஏகஹ அம்சஹ ஏவ ஜீவதாங்கதஹ இதி நார்த்தஹ. அம்சாம்சேன இத்யஸ்ய அர்த்தகஹ பத்மநாபஸ்ய யத் சாமர்த்தியம் வர்த்ததே தாதுஷ சாமர்த்தியஸ்ய
అత్యంత అల్పాంశేన జగతః సృష్టి సంపన్నా, అర్థాత్ మానవాః దేవాదయః సర్వే సామర్థ్యస్య ఏకదేశేన దేవాదయః సృజ్యంతే, సహ పద్మనాభః ఏవ సర్వావతార హేతుభూతః ఇతి ఉచ్యతే. ఏవంచ ఇదానీం ఏతాత్పర్యంతం కిముక్తం, రూపత్రయముక్తం. ఏకం రూపం వర్తతే బ్రహ్మాండాద్ బహిరేవ, పురుషరూపం ఇతి ఉక్తం, తత్ వ్యక్తం న ఆగతం. అనంతరం పురుషరూపమాసీత్ తద్ వ్యక్తతాంగతం. అనంతరం ఇదానీం బ్రహ్మాండవ్యాపకం రూపం వర్తతే తత్ పద్మనాభ రూపం ఇతి ఉక్తం. ఏవంచ ఏతన్నానావతారాణాం నిదానం బీజం అవ్యయం యస్య అంశాంశేన సృజ్యంతే దేవతిర్యం నరాదయః. దేవతిం నరాదయః సర్వే అనేనైవ రూపేణ సృజ్యంతే ఇతి ఏతావదుక్తం. అనంతరం కిముచ్యతే ఇదానీం, స ఏవ ప్రథమం దేవః కౌమారం సర్గమాస్థితః చచార దుశ్చరం బ్రహ్మా పరమహచర్యం అఖండితం. అనంతరం పురుషనామకః హరిః యః ఆసీత్ స ఏవ ఇదానీం సనత్కుమారః ఇతి కుమారరూప అవతారం స్వీకృతవాన్. సహ సనత్కుమారరూపం స్వీకృతవాన్. బ్రహ్మణః చత్వారః మునయః సంజాతాః సనకా సనందనః సనాతనః సనత్కుమారః ఇతి. తే బ్రహ్మపుత్రాః చతుర్ముఖ బ్రహ్మణ పుత్రాః సంతి పరమహంస సన్యాసినః తే చత్వారః సంతి. అయం సనత్కుమారః అన్యః భగవదవతారః. అతః సనకః సనందనః సనాతనః సనత్కుమారః ఇతి బ్రహ్మణః పుత్రాః సాక్షాత్ తే పరమహంసరూపాః. తే ఏవ వైకుంఠం ప్రతి భగవద్దర్శనార్థం గతవంతః. తత్ర ద్వారపాలౌ ఆస్తాం జయః విజయశ్చ. తే ఏతాన్ అంతఃప్రవేష్టుం ప్రతిరోధం కృతవంతౌ. తే ఏవ పరంతు అన్యద్రూపం వర్తతే తద్ సనత్కుమారరూపం. సనత్కుమారః ఇదానీం సాక్షాత్ భగవాన్ ఏవ. సనత్కుమారరూపస్య ప్రయోజనం కిం ఇతి ఉచ్యతే. స ఏవ ప్రథమం దేవః కౌమారం సర్గమాస్థితః ఇత్యస్య సనత్కుమార ఇత్యాఖ్యం అవతారం సహ కృతవాన్. సచార దుశ్చరం బ్రహ్మ బ్రహ్మచర్యం అఖండితం. సహా అత్యంతం బ్రహ్మా ఆసీత్. బ్రహ్మా ఆసీత్ ఇత్యస్య అర్థః కః? బృహంతో హ్యస్మిన్ గుణాః ఇది బ్రహ్మ. అర్థాత్ సకల గుణ పరిపూర్ణః ఇత్యస్య ఇత్యర్థః బ్రహ్మ ఇత్యస్య. లోకశిక్షణార్థం అఖండ బ్రహ్మచర్యం సహ ప్రదర్శితవాన్. కః? సనత్కుమారరూపః సనత్కుమారాఖ్యః పరమాత్మా. ఇదానీం అఖండం బ్రహ్మచర్యం సహ ప్రదర్శితవాన్. ఏవంచ సనత్కుమారరూపస్య ప్రయోజనం కిం నామ? బ్రహ్మచర్యవ్రతం కథం స్వీకరణీయం, కథం బ్రహ్మచర్యవ్రతం పరిపాలనీయం ఇతి దుశ్చరం తపః సమాచరితవాన్. అనంతరం బ్రహ్మచర్యం కీదృశం భవతి ఇతి బ్రహ్మచర్యం అధికృత్య విశేషరూపేణ సర్వం సహ ప్రదర్శితవాన్. అనంతరం ఉచ్యతే సనత్కుమారః ఇతి సనకః సనందనః సనాతనః సనత్కుమారః ఇతి బ్రహ్మణః చతుర్షు పుత్రేషు యః సనత్కుమారః ఇతి వర్తతే తం ప్రతి అయం సాక్షాత్ భగవాన్ నారాయణః సనత్కుమారః. బ్రహ్మచర్యవ్రతం కథం స్వీకరణీయం, కథం సమాచరణీయం ఇతి ఉపదేశం చకార.
एवञ्च सनत्कुमार ब्रह्मणः पुत्रं सनत्कुमारं प्रति अयं साक्षात् भगवान् हरिः सनत्कुमारः किं कृतवान् ब्रह्मचर्यव्रतम् उपदिष्टवान् इति अतः भागवते इदानीं स एव प्रथमं देवदेवः कौमारं सर्गमास्थितः इदानीम् आहत्य भगवतः द्वाविंशति रूपाणि अत्र कथ्यन्ते इदानीं तत्र प्रथमावतारः कः सनत्कुमारावतारः इति अत्र उक्तं द्वितीयं तु भवाय अस्य रसातलतां रहिम उद्धरिष्यन् उपादत्तयज्ञेशः सौकरं वपुः अनन्तरं द्वितीयावतारः कः द्वितीयं तु भवाय अस्य रसातलगतां महीम् उद्धरिष्यन् द्वितीयावतारे रसातलं प्रति भूमिः गता आसीत् हिरण्याक्षः द्वौ हिरण्याक्षौ स्तः एकः भूदेव्याः पुत्रः आदिहिरण्याक्षः अपरः वर्तते हिरण्यकशिपु वर्तते किल तस्य अनुजः हिरण्याक्षः दितिपुत्रः अयं दैत्यः सः भूदेवीति या लक्ष्मीदेव्याः अवतारः वर्तते भूदेवीति तस्याः भूदेव्याः पुत्रः आदिहिरण्याक्षः सोऽपि भूमिं स्वीकृत्य गतवानेव अतः आदिहिरण्याक्षं द्विवारं वराहावतारः समुत्पन्नः प्रथमम् आदिहिरण्याक्षं मारितवान् कः कः मारितवान् हरिः किं रूपं स्वीकृत्य वराहरूपं स्वीकृत्य वराहरूपं स्वीकृत्य तत्र कर्णस्य समीपे ताडनं विधाय आदिहिरण्याक्षं मारितवान् स तु यज्ञवराहः इति उच्यते प्रथमतः यः वराहरूपं स्वीकृतवान् हरिः सः यज्ञवराहः इति आहूतः कुतः यज्ञवराहः इति यद् वराहरूपं स्वीकृतवान् भगवान् हरिः तदानीं तस्य देहादेव यज्ञोपयोगीनि यानि वस्तूनि सन्ति तानि सर्वाण्यपि वस्तूनि भगवतः शरीरादेव समुत्पन्नानि यज्ञसम्बन्धीनि वस्तूनि सृक् सृवः इदानीं दर्भः इत्यादि यानि वस्तूनि सन्ति तानि सर्वाण्यपि यज्ञ उपयोगीनि वस्तूनि सर्वाण्यपि तदानीमेव यज्ञवराहादेव समुत्पन्नानि अतः सः यज्ञवराहः इति उच्यते अन्यः पुनः वराहावतारं स्वीकृतवान् हिरण्याकशिपोः अनुजः यः हिरण्याक्षः आसीत् तस्य वधार्थं द्वितीयवारं पुनः आदि हिरण्य वराहावतारं भगवान् स्वीकृतवान् अतः प्रथम अवतारकाले भूमिः कुत्र गता इदानीं भूमिः रसातलं प्रति गता इति इदानीम् उच्यते अतः अयं यज्ञवराहः इति उच्यते अनन्तरं यज्ञस्य प्रवर्तकोऽपि अयमेव भगवान् इति यज्ञवराहः इति तस्य नामधेयम् उल्लिखितं वर्तते अयं यज्ञवराह अवतारः भगवतः द्वितीयावतारः अनन्तरं तृतीयं ऋषिसर्गं वै देवर्षित्वम् उपेत्य सः तन्त्रं सात्वतमादष्ट निष्कर्म्यं कर्मणां यतः अनन्तरं तृतीयावतारसमुत्पन्नः भगवतः देवर्षित्वम् उपेत्य सः इति वर्तते ऋषिसर्गं ऋषिरूपेण भगवान् अवततार अर्थात् विशालः इति कश्चन महर्षिः आसीत् विशालमहर्षेः पुत्रः कः
देवर्षिः ऐतरेयः महिदासः, ऐतरेयः महिदासः, परन्तु अन्यैः किमुच्यते देवर्षित्वम् इति दृष्ट्वा, ओ नारदः समुत्पन्नः, भगवदवतारः एव अयं नारदः इति अन्यथा वदन्ति, तथा न, परन्तु अत्र देवर्षित्वं कस्य, ऐतरेय महिदासस्य देवर्षित्वं वर्तते, एवञ्च तृतीयावतारः भगवतः महिदास ऐतरेयः, इतरायाः अपत्यं पुमान् ऐतरेयः, महिदासः ऐतरेयः भगवतः तृतीयावतारः। विशाल इति कश्चन ऋषिः आसीत्, तादृशमहर्षेः अयं पुत्रः महिदासः ऐतरेयः। हा, अस्य इदानीम् अवतारस्य किं प्रयोजनं? कुतः महिदासः अवततार? भगवान् हरिः महिदासत्वेन रूपेण अवतारं कुतो वा स्वीकृतवान् इति चेत्, देवर्षिः वर्तते नारदः, तं प्रति मोक्षशास्त्रं यत् पञ्चरात्रं वर्तते, तादृशपञ्चरात्रस्य उपदेशार्थम् ऐतरेयमहिदासरूपं भगवान् स्वीकृतवान्। अन्यान्यपि बहूनि प्रयोजनानि सन्ति, तेषु प्रयोजनेषु मध्ये इदं प्रयोजनम् उल्लिखितं वर्तते तावदेव इति अस्माभिः ज्ञातव्यम्। एवञ्च नारदाय पञ्चरात्रं मोक्षोपयोगिशास्त्रं यत् पञ्चरात्रं वर्तते, तादृशपञ्चरात्रम् उपदिदेश कः? हरिः किं रूपं स्वीकृत्य? ऐतरेयमहिदासरूपं स्वीकृत्य उपदिदेश इति ज्ञायते अत्र। तन्त्रं सात्वतमाचष्ट नैष्कर्ण्यं कर्मणां यतः इति वर्तते, अर्थात् मोक्षशास्त्रं वर्तते, अतः तादृशं ऋषिरूपजन्म इत्यर्थः। नारदाख्यं जीवम् अनुप्रविश्य, अन्यैः किमुच्यते? अन्यैः किमुच्यते अत्र? देवर्षित्वम् इत्यस्य, नारदरूपम् आपाद्य नारदाख्यं जीवम् अनुप्रविश्य सः पञ्चरात्रशास्त्रं चकार प्रवर्तयामास इति अन्यैः लिखितं वर्तते, परन्तु अस्माभिः तथा न अङ्गीक्रियते। अतः तृतीयरूपः कः? ऋषीणां तृतीयरूपः महिदासः ऐतरेयः इति अस्माभिः उच्यते। अनन्तरं पञ्चरात्रं नाम ग्रन्थविशेषम् आचष्ट नारदादेः व्याख्यानं कृतवान् इति। यतः सात्वततन्त्रोक्तानुष्ठानात् कर्मणां नैष्कर्म्यम् इति वर्तते, अर्थात् कर्मणां मोक्षसाधनत्वं स्यात्, नैष्कर्म्यं नाम मोक्षसाधनत्वं स्यात्। कुतः मोक्षसाधनत्वं? सात्वततन्त्रोक्त अनुष्ठानात्, अर्थात् तन्त्रोक्तं यत् अनुष्ठानं वर्तते तादृश अनुष्ठानात् कर्मणां किम् उपलभ्यते? मोक्षसाधनत्वं सिद्ध्यति, तदेव नैष्कर्म्यम् इति अत्र उल्लिखितं वर्तते। अनन्तरं पुनः तुर्ये धर्मकलासर्गे चतुर्थं रूपं किम्? चतुर्थं रूपं पुनः धर्मकलासर्गे नरनारायणौ ऋषी इति वर्तते, भूत्वा आत्मोपशमोपेतम् अकरोत् दुश्चरं तपः इति वर्तते। तुर्ये पुनः चतुर्थावतारे यमधर्मः इति आसीत् किल, तादृश या
धर्म प्रजापति ही इति धर्म प्रजापति ही वर्तते तत्र धर्म प्रजापति मध्ये नरनारायणो समुत्पन्नो तत्र नरनारायण इति नामना हरिः अवततार इति उक्तमस्ति परन्तु नरः अयं शेषस्य अवतारः तत्र हरेः अंशावेशः वर्तते अतः नरः अंशावतारः इति उच्यते अंशावतारः विशेषतः भगवतः अंशः नरावतारे शेषावतारे नरे वर्तते अतः अयं नरः भगवतः हरेः न स्वरूपावतारः किन्तु अंशावतारः इति उच्यते अयं बलरामोऽपि अंशावतारः इत्येव उच्यते न साक्षादवतारः एवमेव नारायणः वर्तते स तु पुनः भगवतः स्वरूपावतारः इति उच्यते एवञ्च उभौ अपि मिलित्वा बदरिकाश्रमं प्रति गतवन्तौ तत्र दुश्चरं यत् तपः आसीत् तादृशतपः समाचरितवन्तौ कौ नरनारायणौ इति उच्यते एवञ्च नरनारायण अवतारस्य प्रयोजनं किम् इति चेत् दुश्चरं तपः कथं समाचरणीयम् इति लोकशिक्षणार्थं तादृशं तपः तैः आचरितं तदानीमेव इन्द्रः तत्र गतवान् गत्वा किं कृतवान् अप्सराभिः साकं तत्र गत्वा नारायणस्य यत् दुष्करं तपः आसीत् तादृशतपः भग्नार्थम् अत्यन्तं प्रयत्नं विहितवान् इन्द्रः कामदेवमपि तत्र स्वीकृत्य गतवान् परन्तु नारायणस्य मनसि कामस्य उद्दीपनार्थम् अतीव प्रयत्नं विहितवान् इन्द्रः तदानीं नारायणेन यद् दुश्चरं तपः समाचरितं तपसा किमपि भवति मम स्थानम् अपगच्छति इन्द्रस्थानम् इति भावयित्वा अयम् इन्द्रः नारायणस्य तपः तपसः प्रतिबन्धकं विधातुं तत्र गतवान् अतः तत्र अप्सरसां प्रयोगः तेन कृतः परन्तु नारायणः किं कृतवान् स्वकीयं यद् उरः वर्तते किल तस्य ताडनेन तस्मादेव उर्वशी समुत्पन्ना ताम् ऊर्वशीं दृष्ट्वा इन्द्रः एव मोहाविष्टस्सन् ऊर्वशीम् अनुसृत्य वेगेन धावति स्म अतः भगवति हरौ यः कामस्य उद्दीपनार्थं काममाधातुं यः प्रयत्नं कृतवान् इन्द्रः सः एव कामेन आविष्टस्सन् ऊर्वशीं प्राप्तुं तस्याः पृष्ठतः वेगेन धावनं कृतवान् अतः भगवतः यत् तपः आसीत् तत् अत्यन्तं दुश्चरं तपः भगवतः विरोधं कर्तुं केनापि न शक्यते इति अयं पाठः तदानीं समुत्पन्नः एवं चतुर्थावतारसम्पन्नः पुनः पद्मावत्याः अन्यत् कार्यं वर्तते सर्वेषाम् अन्यत् कार्यं स्यात् अतः इदानीं एवं किल पद्मावती Thank you, Acharya. It was really very interesting. I never hear a lot of these things. Samichin. Idanim punaha shvaha kurma. Okay. Purushvaha. Parashvaha. Parashvaha. Parashvaha kurma. Okay. Haraye namaha. Haraye namaha. Dhanyavadaha. Kusundaram. Yasunam. Haraye namaha.